EPG पाठशालायां भवतां सर्वेषां हार्दं स्वागतं। वैयाकरण सिद्धांत कौमुदी नामके ग्रन्थे यत् संज्ञाप्रकरणं वर्तते तद्विषये चत्वारः पाठाः अतिक्रान्ताः। अयं पञ्चमः पाठः संज्ञाप्रकरणविषये प्रस्तूयते। तत्र प्रथमे पाठे मङ्गलाचरणं पुनश्च प्रत्याहारनिर्माणविधिः अधीतः। द्वितीये पाठे रप्रत्याहारसिद्धिः कृता, तेनैव समं स्वरभेदाः अधीताः। तृतीये पाठे सावर्ण्यविषयः आसीत्। तत्र सवर्णसंज्ञाविधायकं सूत्रमधीतं, पुनश्च उच्चारणस्थानानि यत्नाः च अधीताः। चतुर्थे पाठे सवर्णसंज्ञाविषयकः कश्चन अवशिष्टः विषयः परिसमापितः। ततः परं ग्रहणकशास्त्रम् अधीतं, तन्नाम अणुदित्सवर्णस्य चाप्रत्ययः इति सूत्रस्य विचारः कृतः। तदनन्तरं वृद्धिसंज्ञा, गुणसंज्ञा, धातुसंज्ञा च अस्माभिः पठिता। अस्मिन् पाठे संज्ञाप्रकरणे अवशिष्टाः संज्ञाः चर्चयिष्यन्ते। उपचतुर्दश संज्ञाः अस्मिन् पाठे चर्चाविषयत्वं गमिष्यन्ति। तत्र आदौ निपातसंज्ञाम् अध्येष्यामहे। सूत्रकारः सूत्रं प्रस्तौति प्राग्रीश्वरान् निपाताः इति। एतद् संज्ञासूत्रमपि अस्ति, अधिकारसूत्रमपि अस्ति। अत्र पदच्छेदः प्राक् रीश्वरात् निपाताः इति। वृत्तौ इत्यधिकृत्य इत्येवं लिखितं वर्तते। अष्टाध्याय्याः प्रथमाध्यायस्य चतुर्थे पादे इदं सूत्रं प्राग्रीश्वरान् निपाताः इति सूत्रं वर्तते। अस्य संख्या अस्ति 56। ततः अग्रे तत्रैव प्रथमाध्यायस्य चतुर्थे पादे 97तमं सूत्रं वर्तते अधिरीश्वरे इति। अत्रत्यस्य एव रीश्वर इति भागस्य अनुकरणं प्रकृते प्राग्रीश्वरान् निपाताः इति सूत्रे कृतं वर्तते। तन्नाम प्रथमाध्यायस्य चतुर्थपादस्य 56तमात् सूत्रादारभ्य अधिरीश्वरे इत्यस्य सूत्रस्य रीश्वरशब्दात् प्राक् येषाम् उल्लेखः कृतः ते सर्वेपि निपातसंज्ञकाः मन्तव्याः। एवं प्रकृतसूत्रादारभ्य अधिरीश्वरे इति एतत् सूत्रं यावत् निपातशब्दस्य अनुवृत्तिः सर्वत्र करणीया भवति। तस्मात् अष्टाध्याय्याः एषः भागः निपाताधिकारः अस्ति इति अपि वक्तुं शक्नुमः। पुनश्च अस्मिन् अधिकारे वर्तमानेषु सूत्रेषु उल्लिखितानां निपातः इति संज्ञा एतेन सूत्रेण क्रियते। अतः एव संज्ञासूत्रमपि एतदस्ति, अधिकारसूत्रमपि एतदस्ति। एवञ्च एषः समग्रः अध्यायः भागः निपातसंज्ञाधिकारः अस्ति इति वयं वदामः। अस्मिन् सूत्रे अधिरीश्वरे इत्यस्य सूत्रस्य रेफसहितस्य रीश्वर इति भागस्य अनुकरणं कृतम् इति आदौ उक्तं। तस्य स्थाने केवलम् ईश्वर इति भागस्य अपि अनुकरणं सुशकं, किन्तु सूत्रकारः तथा न करोति। तत्र व्याख्याकाराः स्पष्टीकरणं कुर्वन्ति, केवलम् अधिरीश्वरे इत्यत्र सूत्रे एव ईश्वरशब्दः वर्तते इति नास्ति। अन्यत्रापि तृतीयाध्यायस्य चतुर्थे पादे ईश्वरे तोसुन् कसुनौ इत्येवं सूत्रं वर्तते। किन्तु रीश्वर इति भागः तु समग्रे शास्त्रे केवलम् अधिरीश्वरे इत्यत्र एव वर्तते। अतः प्रकृतसूत्रे रेफसहितस्य रीश्वरशब्दस्य ग्रहणं स्पष्टार्थं भवति इति व्याख्याकाराः वदन्ति। एतेन सूत्रेण नैकेषां शब्दानां निपातसंज्ञां विधाय निपात एका जनां स्वरादिनिपातमव्ययम् इत्यादिषु सूत्रेषु सूत्रकारः असकृत् एतां संज्ञां प्रयुङ्क्ते। इदानीं मूले चादयो सत्त्वे इति सूत्रं वर्तते। इदमपि संज्ञासूत्रमेव। एतस्य सूत्रस्य क्रमः भवति प्रथमाध्यायस्य चतुर्थपादस्य
षट्पञ्चाशत् इति। एवञ्च प्राग्रीश्वरान्निपाताः इत्यतः साक्षात् अनन्तरं चादयो सत्त्वे इति सूत्रं पठितम् इति वयं ज्ञातुं शक्नुमः। तस्मादेव चादयो सत्त्वे इत्यत्र अनुवृत्त्या निपाताः इति शब्दः प्राप्यते। एवञ्च वृत्तौ उक्तम् अद्रव्यार्थाः चादयः निपातसंज्ञाः स्युः इति। प्राग्रीश्वरान्निपातः इत्यस्मिन् संज्ञाधिकारे पठितम् एतत् सूत्रं, तस्मात् एतेन सूत्रेण चादीनां निपातसंज्ञा भवति इति तु स्पष्टमेव। अथ के चादयः इति प्रश्नः भवति। अष्टाध्याय्याः परिशिष्टत्वेन गणपाठः पठितः वर्तते। तत्र चादीगणे ये शब्दाः सङ्गृहीताः सन्ति ते सर्वे अपि चादयः। तत्र च, वा, ह, अह, एव, एवं, नूनं, शश्वत्, पशु, युगपत्, भूयस्, कुपित्, चेत्, कच्चित्, किञ्चित्, नय, यावत्, तावत्, स्वाहा, स्वधा, खलु, किल, अथ, सुष्ठु, स्म, हे, भोः, अये इत्यादयः अन्तर्भवन्ति। एषः चादिगणः आकृतिगणः वर्तते। तन्नाम चादिषु ये उपसप्ततिशब्दाः पठिताः तैः सह चादिभिः शब्दैः साम्यतां वहन्तः अन्येपि शब्दाः अत्र सङ्ग्रहीतुं शक्यन्ते। चादयः असत्त्वे इत्यत्र असत्त्वे एव चादीनां निपातसंज्ञा उच्यते। सत्त्वं नाम द्रव्यं। व्याकरणदृष्ट्या लिङ्गसङ्ख्याकारकान्वितं यद् भवति तद् द्रव्यम् इति वक्तुं शक्नुमः। तत्र छागः पशुः इत्यस्मिन् वाक्ये यः पशुशब्दः वर्तते सः शब्दः चादिगणे पठितः वर्तते, किन्तु तथापि प्रकृते छागः पशुः इत्यत्र विद्यमानः पशुशब्दः निपातसंज्ञां न प्राप्नोति। कस्मात्? द्रव्यवाचकत्वात्। किन्तु अपरत्र लोधं नयन्ति पशुमन्यमानाः इति वाक्ये प्रयुक्तः पशुशब्दः निपातसंज्ञां प्राप्नोति, यतः अत्र सम्यक् इत्यस्मिन् अर्थे पशुशब्दः पठितः। एवं चादयो सत्त्वे इत्यस्य सूत्रस्य विचारः परिसमाप्तः। ततः परं प्रादयः इति अग्रिमं सूत्रं प्रस्तौति। एतदपि संज्ञासूत्रं चादयो सत्त्वे इत्यतः साक्षादनन्तरं प्रादयः इति सूत्रं पठितं वर्तते। प्रादयः इत्यत्र प्र आदयः इत्येवं सन्धिविग्रहं दर्शयितुं शक्नुमः। अस्मिन् सूत्रे अनुवृत्त्या चादयो सत्त्वे इत्यस्मात् सूत्रात् असत्त्वे इति पदं लभ्यते। तथैव प्राग्रीश्वरान्निपाताः इति सूत्रात् निपातशब्दः लभ्यते। एवञ्च असत्त्वे प्रादयः निपाताः इति संज्ञां प्राप्नुवन्ति अथवा निपातसंज्ञकाः भवन्ति इति वक्तुं शक्नुमः। तत्र ग्रन्थकारः अनुवृत्तौ लिखति अद्रव्यार्थाः प्रादयः तथा। तथा इत्युक्ते यथा चादयः सन्ति तथैव एते प्रादयः, तन्नाम निपातसंज्ञकाः इति। प्र, परा, अप, सम् इत्यादयः प्रादयः शब्दाः अग्रे मूले एव परिगणयिष्यन्ते। अत्रापि असत्त्वे इत्यस्य अनुवृत्तिः भवति। तस्मात् सत्त्ववाचिनः प्रादयः निपातसंज्ञां न लभन्ते। तस्मादेव पराः सेनाः इति वाक्ये परा इति शब्दः श्रेष्ठवाचकः। एषः अत्र सेना इत्यस्य शब्दस्य विशेषणम्। अतः एव अत्र लिङ्गसङ्ख्याकारकान्वितत्वात् पराशब्दः प्रादयः इति सूत्रेण निपातसंज्ञां न प्राप्नोति। ततः परम् उपसर्गाः क्रियायोगे इति एकं सूत्रं, पुनश्च गतिश्च इति द्वितीयं सूत्रम्। एतत् सूत्रद्वयमपि चिन्तनार्थम् एकत्र एव स्वीकृतं वर्तते ग्रन्थकारेण। एतत् सूत्रद्वयमपि संज्ञासूत्रम्। अत्र अनुवृत्त्या प्रादयः इति सूत्रात् प्रादयः इति शब्दः लभ्यते, पुनश्च निपाताः इति शब्दः अपि लभ्यते। एवञ्च वृत्तौ उक्तं प्रादयः क्रियायोगे उपसर्गसंज्ञाः गतिसंज्ञाः च स्युः। प्र, परा, अप, सम, अनु, अव, निस्, निर्, दुस्, दुर्, वि, आङ्, नि, अधि, अपि, अति, सु, उद्, अभि, प्रति, परि, उप च एते सर्वे प्रादयः भवन्ति। प्रकृतसूत्रस्य बलेन केवलं क्रियायोगे प्रादीनां द्वे संज्ञे प्राप्नुतः। तत्र एका उपसर्गसंज्ञा, द्वितीया गतिसंज्ञा इति। इदानीं प्रवृद्धं कृतं प्रकृतम्
इत्येवं यदा प्रकृतशब्दः क्रियते तदा यद्यपि प्रकृतशब्दे प्र इति एषः कृतशब्देन सह दृश्यते, तथापि अर्थदृष्ट्या तु प्र इत्यस्य सम्बन्धः साक्षात् कृतशब्देन नास्ति, किन्तु वृद्धशब्देन सह वर्तते। वैयाकरणानां मते उपसर्गाः इतरे च निपाताः स्वयम् अर्थवन्तः न सन्ति, अपि तु क्रियाणां कारकाणाञ्च अर्थद्योतकाः भवन्ति। तत्रापि उपसर्गाः केवलं क्रियाणां विशेषान् अर्थान् द्योतयन्ति। उपसर्गाणां क्रियाभिः सह संयोगे त्रिविधा गतिः भवति इति उच्यते। धात्वर्थं बाधते कश्चित्, कश्चित् तम् अनुवर्तते, तमेव विशिनष्ट्यन्यः उपसर्गगतिस्त्रिधा। ततः परं निपातानां विचारं समाप्य अग्रिमं विषयं प्रति गच्छति ग्रन्थकारः। तत्र विभाषासंज्ञा सम्प्रति उच्यते। सूत्रं वर्तते नवेति विभाषा, पदच्छेदः न वा इति विभाषा। वृत्तौ उच्यते निषेधविकल्पयोः विभाषासंज्ञा स्यात् इति। सूत्रे प्रयुक्तः इति शब्दः न शब्देन वा शब्देन च अभिसम्बध्यते, तेन न इति वा इति च विभाषासंज्ञां प्राप्नोति इत्येवम् एतस्य सूत्रस्य अर्थः बोद्धव्यो भवति। शब्दः प्रकाशसदृशः भवति। रात्रौ प्रकाशाभावात् वयं वस्तूनि द्रष्टुं न शक्नुमः। यदा दीपं प्रज्वालयामः तदा प्रकाशस्य कारणेन वयं वस्तूनि द्रष्टुं शक्नुमः। तेनैव समं वयं स्वयं प्रकाशमपि द्रष्टुं शक्नुमः। शब्दस्य उच्चारणे अपि तथैव भवति। शब्दश्रवणेन शब्दार्थस्य बोधः भवति, तेनैव समं शब्दस्य अपि ज्ञानं भवति। व्यवहारे यदा कस्यापि शब्दस्य अनन्तरम् इति शब्दः प्रयुज्यते तदा सः शब्दः अर्थपरकः न तिष्ठति, किन्तु शब्दपरकः भवति। व्यवहारे यदा कस्यापि शब्दस्य अनन्तरम् इति शब्दः प्रयुज्यते तदा अर्थपरकस्य स शब्दः शब्दपरकः भवति, किन्तु शास्त्रे यदा कस्यचित् शब्दस्य अनन्तरम् इति शब्दः प्रयुज्यते तदा आदौ एव शब्दपरकः सः शब्दः इति शब्दकारणेन अर्थपरकः भवति। इत्थं यदि न वा विभाषा इति सूत्रम् अभविष्यत् तर्हि न वा एतयोः शब्दयोः विभाषासंज्ञा प्रसक्ता अभविष्यत्। तदानीं विभाषा श्वेः इत्यादिषु सूत्रेषु साक्षात् श्वी धातोः स्थाने न वा इति एतौ आदेशौ कर्तव्यौ अभविष्यताम्, किन्तु न वा इति इत्येवम् उक्तत्वात् उभौ अपि न वा एतौ स्वस्व अर्थपरकौ जातौ। तेन न इत्यनेन तस्य अर्थः तन्नाम निषेधः ग्रहीष्यते, एवञ्च वा इत्यनेन वा शब्दस्य अर्थः तन्नाम विकल्पः ग्रहीष्यते। अतः एव वृत्त्यामुक्तं निषेधविकल्पयोः विभाषासंज्ञा भवति इति। विभाषाशब्दस्तु लोके विकल्पार्थकः प्रसिद्धः एव खलु। अतः शास्त्रे पुनरपि विभाषासंज्ञाकरणं कस्मात् इति शङ्का जायते। तत्र उच्यते लोकवत् शास्त्रे एषः शब्दः न केवलं विकल्पपरः अपि तु विकल्पनिषेधपरः च भवति। अतः निषेधविकल्पौ मिलित्वा विभाषापदवाच्यौ भवताम् इति अभिप्रायेण अत्र विभाषासंज्ञा बोधिता वर्तते। विभाषा त्रिविधा भवति। तद्यथा प्राप्तविभाषा, अप्राप्तविभाषा तथैव च प्राप्ताप्राप्तविभाषा इति। प्राप्तविभाषायाः उदाहरणं पश्यामः। वर्णाश्रमेतर शब्दः वर्तते। अस्मिन् शब्दे अन्ते इतर शब्दः अस्ति। अस्य सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनामसंज्ञा भवति, किन्तु द्वन्द्वे च इति सूत्रेण द्वन्द्वान्ते श्रूयमाणस्य इतरशब्दस्य सर्वनामसंज्ञायाः निषेधः भवति। तदा वर्णाश्रमेतरशब्दात् यदा जस् प्रत्ययः परे भवति तदा पुनरपि विभाषा जसि इति सूत्रं प्रवृत्तं भवति।
विभाषा त्रिविधा भवति, प्राप्तविभाषा, अप्राप्तविभाषा, प्राप्ताप्राप्तविभाषा च। तत्र प्राप्तविभाषाम् आदौ अवगच्छामः। तदर्थं वर्णाश्रमेतरशब्दः वर्तते, तस्य चिन्तनं कुर्मः। अत्र वर्णश्च आश्रमश्च वर्णाश्रमौ इति द्वन्द्वः समासः वर्तते। वर्णाश्रमाभ्याम् इतरः वर्णाश्रमेतरः इत्येवम् एषः शब्दः सिद्ध्यति। अत्र समासे अन्ते यः इतरशब्दः वर्तते तस्य सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनामसंज्ञा भवति। किन्तु द्वन्द्वान्ते श्रूयमाणस्य इतरशब्दस्य एषा संज्ञा न भवति इति द्वन्द्वे च इति अस्य सूत्रस्य आशयः। एवञ्च वर्णाश्रमेतरशब्दस्य द्वन्द्वे च इति सूत्रेण सर्वनामसंज्ञा निषिद्धा भवति। अनन्तरं वर्णाश्रमेतर जस् इति यदा स्थितिः भवति, अत्र जस् इत्येषः प्रथमा बहुवचनप्रत्ययः भवति। एवञ्च वर्णाश्रमेतर जस् इति स्थितौ पुनरपि किञ्चित् सूत्रं प्राप्नोति, विभाषा जसि इति। इदानीं वर्णाश्रमेतर जस् इति स्थितौ आदौ एव वर्णाश्रमेतर शब्दस्य सर्वनामसंज्ञा निषिद्धा वर्तते। विभाषा जसि इति सूत्रं तमेव प्राप्तं निषेधं विकल्पयति। तेन पक्षे एषः निषेधः तिष्ठति, पक्षे च निवृत्तः भवति। एवञ्च विभाषा जसि इति सूत्रेण प्राप्तः निषेधः विकल्प्यते। अतः एषा प्राप्तविभाषा इति उच्यते। फलतः वर्णाश्रमेतराः इति एकं रूपं प्राप्यते, पुनश्च यदा सर्वनामसंज्ञा प्राप्नोति तदानीं वर्णाश्रमेतरे इति द्वितीयं रूपं प्राप्यते। एतद् प्राप्तविभाषायाः उदाहरणम् अस्माभिः दृष्टम्। इदानीम् अप्राप्तविभाषाम् अवगच्छेम। द्वितीयशब्दः वर्तते। एषः शब्दः तीयप्रत्ययान्तः अस्ति। एवञ्च अस्य द्वितीयशब्दस्य सर्वनामसंज्ञा सर्वथा नास्ति। किन्तु द्वितीय ङे इति यदा स्थितिः भवति, एषः ङे इति चतुर्थी एकवचनप्रत्ययः विद्यते। एवञ्च द्वितीय ङे इति स्थितौ तीयस्य ङित्सु विभाषा इति किञ्चित् सूत्रं प्राप्नोति। एतत् सूत्रं तीयप्रत्ययान्तस्य द्वितीयशब्दस्य विभाषया सर्वनामसंज्ञां प्रापयति। एवञ्च वयं पश्यामः यद् द्वितीयशब्दस्य सर्वनामसंज्ञा कदापि न प्राप्ता आसीत्, किन्तु इदानीं तीयस्य ङित्सु विभाषा इति सूत्रम् अप्राप्तां सर्वनामसंज्ञां विकल्पेन प्रापयति। तस्मादेव एतद् अप्राप्तविभाषायाः उदाहरणम् इति वयं वक्तुं शक्नुमः। इदानीं या द्विप्रकारिका विभाषा अस्माभिः उक्ता, तदर्थं तु लोके विभाषाशब्दः प्रसिद्धः एव वर्तते। तदर्थं शास्त्रे विभाषासंज्ञा करणीया न भवति। किन्तु इतः अग्रे विभाषायाः यः तृतीयः प्रकारः प्रस्तूयते, तस्य साधनार्थं शास्त्रे विशेषतया विभाषासंज्ञा कृता वर्तते। स च तृतीयः प्रकारः अस्ति प्राप्ताप्राप्तविभाषा इति। अस्याः अवगमनार्थं द्विधातोः लिट् लकारे कीदृशी प्रक्रिया भवति इति किञ्चित् चिन्तयामः। आदौ श्वी लिट् इति स्थितिः भवति। इदानीं प्रथमपुरुष एकवचने श्वीतिप् इति स्थितिः भवति। एवञ्च तत्रैव प्रथमपुरुष द्विवचने श्वी तस् इति स्थितिः भवति। वचिस्वपि यजादीनां किति इति किञ्चन सूत्रं वर्तते। वयं पूर्णतया सर्वाणि सूत्राणि न चर्चयामः, केवलम् आशयस्य चिन्तनं कुर्मः। एवञ्च अस्माकम् उदाहरणानां परिपोषणार्थम् एतेषां सर्वेषाम् उपयोगं कुर्मः। एतत् सूत्रं श्वी तस् इति स्थितौ तु सम्प्रसारणं कर्तुं समर्थं,
किन्तु श्वीतिप् इति स्थितौ सम्प्रसारणं कर्तुं न समर्थम्। एवञ्च श्वीतिप् इत्यत्र सम्प्रसारणं न प्राप्नोति, श्वीतस् इत्यत्र तु सम्प्रसारणं प्राप्नोति वचिस्वपि यजादीनां किति इति सूत्रस्य बलेन। तदानीं विभाषा श्वेः इति सूत्रं प्राप्नोति। एतत् सूत्रं किं करोति इत्युक्ते श्वीतिप् इति स्थितौ अप्राप्तं सम्प्रसारणं विकल्पेन प्रापयति। पुनश्च श्वीतस् इति स्थितौ प्राप्तं सम्प्रसारणं विकल्पयति। वचिस्वपि यजादीनां किति इति सूत्रेण श्वीतिप् इत्यत्र सम्प्रसारणं न प्राप्नोति, श्वीतस् इत्यत्र नित्यं सम्प्रसारणं प्राप्नोति इति उक्तमासीत्। तस्यां स्थितौ विभाषा श्वेः इति सूत्रं किं करोति इत्युक्ते श्वीतिप् इत्यत्र अप्राप्तं सम्प्रसारणं प्रापयति विकल्पेन, पुनश्च श्वीतस् इत्यत्र प्राप्तं सम्प्रसारणं विकल्पयति। तस्मादेव कारणात् यदा सम्प्रसारणं भवति तदानीं श्वीतिप् इति इतः शुशाव इति रूपं प्राप्यते। एवञ्च यदा सम्प्रसारणं न भवति तदानीं शिश्वाय इति रूपं प्राप्यते। एवञ्च श्वीतस् इति स्थितौ यदा सम्प्रसारणं क्रियते तदानीं शुशुवतुः इति रूपं प्राप्यते। एवञ्च यदा सम्प्रसारणं न क्रियते तदानीं शिश्वीयतुः इति रूपं प्राप्यते। सा इयं प्राप्ताप्राप्तविभाषा इति उच्यते। सूत्रे विभाषा इति पदं वा अन्यत्रस्याम् उभयथा इत्यादीनां सर्वेषामपि विकल्पवाचकानां शब्दानाम् उपलक्षणं भवति। तस्मात् अस्मिन् शास्त्रे सर्वेपि एते शब्दाः निषेधविकल्पयोः बोधकाः अस्माभिः ग्रहीतव्याः। एवञ्च अत्र नवेति विभाषा इत्यस्य सूत्रस्य चिन्तनं समाप्तं। ततः परं स्वं रूपं शब्दस्याशब्दसंज्ञा इति सूत्रं ग्रन्थकारः प्रस्तौति। अत्र पदच्छेदः भवति स्वं रूपं शब्दस्य अशब्दसंज्ञा इत्येवम्। अशब्दसंज्ञा इत्यत्र समासः अपि ज्ञेयः। शब्दे संज्ञा शब्दसंज्ञा। अत्र शब्दे इत्यनेन शब्दशास्त्रे इति अर्थः ज्ञेयः। एवञ्च शब्दशास्त्रे या विधीयते सा संज्ञा शब्दसंज्ञा इति एवम् उच्यते। एवञ्च न शब्दसंज्ञा अशब्दसंज्ञा एवं प्रकारेण एषः समासः अस्माभिः ज्ञेयः। अत्र वृत्तौ उच्यते शब्दस्य स्वं रूपं संज्ञी। शब्दशास्त्रे या संज्ञा तां विना। शब्दश्रवणेन यथा तदर्थस्य प्रत्ययः भवति तथैव स्वयं शब्दस्य ज्ञानमपि भवति। व्यवहारे यथा प्रकाशस्य स्वस्य दर्शनं गौणं, प्रकाशेन प्रकाश्यमानानां वस्तूनां दर्शनं मुख्यं, तथैव शब्देन ज्ञायमानस्य अर्थस्य ग्रहणं मुख्यं, शब्दस्य तु ग्रहणं गौणं भवति। किन्तु व्याकरणशास्त्रे तथा मा भवतु इत्यतः उक्तं स्वं रूपं शब्दस्य अशब्दसंज्ञा इति। अस्य सूत्रस्य अर्थः द्वयोः भागयोः ज्ञातव्यः भवति। तत्र प्रथमः स्वं रूपं शब्दस्य इति, द्वितीयः भागः अशब्दसंज्ञा इति। इदानीं वयं स्वं रूपं शब्दस्य इत्यस्य भागस्य चिन्तनं कुर्मः। व्यवहारवत् यदि शास्त्रे अपि शब्देन अर्थस्यैव बोधः मुख्यतया भवेत् तर्हि राज्ञो यत् इति यत् सूत्रं वर्तते तेन विहितः यः यत् प्रत्ययः सः प्रत्यक्षं कस्मादपि महाराजात् परं करणीयः भवेत्। किन्तु कश्चन राजा प्रातिपदिकं भवितुं नार्हति। पुनश्च राजा व्यक्तिः, यत् इति तु ध्वन्यात्मकः प्रत्ययः शब्दः, द्वयोः पौर्वापर्यं कथं करणीयम्? अतः राजन् शब्देन राजपर्यायाः नृप महीपालादयः शब्दाः उपस्थिताः भवन्ति। तेषां वारणाय प्रकृतसूत्रे उक्तं व्याकरणशास्त्रे शब्दः संज्ञा भवति, शब्दस्य स्वं रूपं च संज्ञी भवति इति। रूपग्रहणं कस्मात् कृतम् इति शङ्का जायते। तत्र व्याख्याकारः स्पष्टीकुर्वन्ति शब्देन अत्र अर्थवत् शब्दस्वरूपम् अपेक्षितम्, अतः अत्र
रूपशब्दस्य ग्रहणं सूत्रे कृतं वर्तते। अतः व्यवहारे एवम् अत्र स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रविषयकं विश्लेषणं समाप्तं। ततः परं येन विधिस्तदन्तस्य इति सूत्रं चिन्तनाय वयं स्वीकुर्मः। अत्र तदन्तस्य इत्यत्र सः अन्ते यस्य सः तदन्तः एवं प्रकारेण समासः ज्ञातव्यः भवति। एतदपि संज्ञासूत्रं वर्तते। तत्र अनुवृत्त्या स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रात् विभक्तिविपरिणामेन स्वस्य रूपस्य इति एवं शब्दद्वयस्य ग्रहणं कर्तव्यं भवति। एवञ्च वाक्यं भवति येन विधिः सः तदन्तस्य स्वस्य रूपस्य च संज्ञा भवति। उदाहरणेन वयम् एतस्य सूत्रस्य तात्पर्यम् अवगच्छामः। एरच् इति किञ्चन सूत्रं वर्तते। इदानीं येन विधिस्तदन्तस्य इत्यस्मिन् सूत्रे विधिशब्देन विधानक्रिया बोद्धव्या भवति। एवञ्च सूत्रकारः पाणिनिः स्वयम् अत्र विधानक्रियायाः कर्ता मन्तव्यः। एवञ्च एरच् इत्यत्र अच् प्रत्ययस्य विधानं वर्तते। येन विधिस्तदन्तस्य इत्यत्र येन इत्यत्र करणे तन्नाम साधने अर्थे तृतीया विभक्तिः प्रयुक्ता वर्तते। करणं तावत् परतन्त्रं भवति, करणं व्यापारवच्च भवति। एवञ्च एरच् इत्यस्मिन् सूत्रे एहे इत्येतत् ई शब्दस्य पञ्चम्यन्तं रूपं वर्तते। अत्र धातोः इति पदम् अनुवर्तते। कर्ता पाणिनिः इकारेण करणेन धातोः परम् अच् प्रत्ययस्य विधानं करोति। तत्र पञ्चम्यन्तः इकारः धातोः इति शब्दस्य विशेषणम् अस्ति। इकारस्य व्यापारः अत्र वर्तते इकारात् इतरेषां वर्णानां व्यावर्तनमिति। एवं येन विधिस्तदन्तस्य इत्यस्मिन् सूत्रे येन इति तृतीयान्तेन पदेन विशेषणम् एव उच्यते। तद् विशेषणं तदन्तस्य शब्दस्वरूपस्य बोधकः भवति, स्वस्य च रूपस्य बोधकः भवति इति अर्थः फलति। अथ उदाहरणं स्वीकुर्मः। तत्र प्रथमः यः भागः विशेषणं तदन्तस्य बोधकः भवति, तस्य उदाहरणं चयः इति एतादृशः अस्ति। अत्र ची धातुः वर्तते। एरच् इत्यत्र धातोः इत्यस्य अपि सूत्रस्य अनुवृत्तिः भवति। एवञ्च एहे धातोः अच् इत्येवं लभ्यते। एहे इति धातोः इत्यस्य विशेषणं भवति। केन करणेन केन विशेषणेन वा विधिः जायमानः अस्ति इति चेत् ई इत्यनेन। सः कस्य विशेषणमस्ति इति चेत् धातोः इत्यस्य विशेषणमस्ति। एवञ्च येन विधिस्तदन्तस्य इति सूत्रबलेन एहे धातोः इत्यस्य इकारान्तात् धातोः इति एतादृशः अर्थः प्राप्यते। तस्मादेव ची इति इकारान्तात् धातोः अच् प्रत्ययः क्रियते। तदनन्तरं ची अच् चकारस्य लोपे कृते ची अ, गुणे कृते चे अ, तत्र अयादेशे कृते गुणे कृते चे अ, पुनश्च अयादेशे कृते चय अ, एवञ्च चय, पुनः विभक्तिकार्यं यदा कुर्मः तदा इति रूपं प्राप्यते। इदानीं द्वितीयः येन विधिस्तदन्तस्य इत्यस्य भागः अस्ति विशेषणं स्वस्य रूपस्य बोधकं भवति। यथा अयः इति रूपमस्ति। अयः इत्यत्र इ अच् इति स्थितिः भवति। पुनश्च एरच् अत्र इ इति कश्चन इण् गतौ इति धातुः वर्तते, तद्वाचकः ई शब्दः। एवञ्च एरच् इति सूत्रं प्राप्नोति, धातोः इत्यस्य अनुवृत्तिः तत्र भवति। एहे इति पञ्चमी एकवचनान्तं, धातोः इत्यपि पञ्चमी एकवचनान्तम्, एवञ्च एहे इति धातोः विशेषणं भवति। तस्मात् ई रूपात् धातोः ई शब्दस्वरूपात् धातोः अच् प्रत्ययः भवति इति अर्थः फलति। पुनश्च पूर्वोक्तरीत्या अनुबन्धलोपः, गुणः, अयादेशः एतत् सर्वं कृत्वा ततः अयः इति रूपं प्राप्यते। एवमत्र येन विधिस्तदन्तस्य इत्यस्य भागस्य चर्चा अस्माभिः परिसमापिता। एवं येन विधिस्तदन्तस्य इत्यस्य विश्लेषणमत्र समाप्तं। पुनश्च मूले ग्रन्थकारः वदति समासप्रत्ययविधौ प्रतिषेधः। एतादृशस्य तदन्तविधेः समासविधौ प्रतिषेधः भवति। तस्मादेव द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति सूत्रेण
यः श्रितादिभिः शब्दैः सह समर्थद्वितीयान्तस्य समासः उक्तः तस्य श्रितान्तैः सह प्राप्तिर्न भवति। तस्मादेव कृष्णं श्रितः इति कृष्णश्रितः तु भवति, किन्तु कृष्णं परमश्रितः इत्यत्र कृष्णपरमश्रितः एतादृशः समासः भवितुं नार्हति। पुनश्च उक्तं प्रत्ययविधौ अपि तदन्तविधेः प्रतिषेधः। तत्र उदाहरणम् उच्यते नडादिभ्यः नडादयः शब्दाः सन्ति तेभ्यः गोत्रापत्ये अर्थे फक् प्रत्ययः उक्तः। एवञ्च नाडायनः इति रूपं सम्पद्यते, किन्तु नडाद्यन्ताः शब्दाः ये सन्ति किं तेभ्यः अपि गोत्रापत्ये अर्थे फक् प्रत्ययः कर्तुं शक्यते इति चेत् न। तस्मादेव सूत्रनडः इति शब्दात् गोत्रापत्ये अर्थे फक् प्रत्ययः भवितुं नार्हति। प्रत्युत अत इय इति सूत्रेण इय प्रत्ययः भवति, तेन सौत्रनाडिः इति रूपं प्राप्यते। अधुना समासविधौ यः तदन्तविधिप्रतिषेधः उक्तः पुनश्च प्रत्ययविधौ यः तदन्तविधिप्रतिषेधः उक्तः तस्य प्रतिषेधस्य क्वचित् बाधः भवति, एवञ्च तदन्तविधेः पुनराविष्कारः भवति। तद् कुत्र भवति इति चेत् उगिद् वर्णग्रहणे एतद् भवति। नाम उगिद् विषये सः प्रतिषेधः नास्ति, तत्र तदन्तविधिः अवश्यं भवति। पुनश्च वर्णग्रहणविषये अपि एषः तदन्तविधिः अवश्यं भवति। तदनन्तरं ग्रन्थकारः विरामोऽवसानम् इति सूत्रं कथयति। एतद् सूत्रम् अत्यन्तं स्पष्टमस्ति। वर्णानाम् अभावः अवसानसंज्ञः भवति इति एतस्य स्पष्टः अर्थः। एतादृशीम् अवसानसंज्ञां कृत्वा वावसाने खरवसानयोर्विसर्जनीयः इत्यादिषु सूत्रेषु सूत्रकारः एतां संज्ञां प्रयुङ्क्ते। ततः परं परसन्निकर्षः संहिता इति सूत्रं वर्तते। अत्र संहिता संज्ञा विहिता अस्ति। कस्य विहिता अस्ति इति चेत् परः तन्नाम अतिशयितः, सन्निकर्षः नाम सामीप्यं। वर्णेषु एकस्य वर्णस्य उच्चारणानन्तरं द्वितीयवर्णस्य उच्चारणे न्यूनातिन्यूनम् अर्धमात्राकालात्मकं व्यवधानम् अवश्यं भवति, किन्तु यदा ततोपि अधिकं व्यवधानं न भवति तदा द्वयोः वर्णयोः परः सन्निकर्षः उच्यते। एवञ्च एतादृशः परः सन्निकर्षः संहितासंज्ञया उच्यते। ततः परं सुप्तिङन्तं पदम् इति सूत्रम् उपात्तं वर्तते। अत्र पदसंज्ञा विहिता। कस्य पदसंज्ञा इत्यत्र उच्यते सुबन्तस्य पदसंज्ञा, तिङन्तस्य च पदसंज्ञा इति। सुप् इत्यत्र 21 प्रत्ययाः वर्तन्ते। सुऔजस् अमौट् षष्ठाभ्यां बिस् ङेभ्यां ब्यस् ङसिभ्यां भ्यस् ङस् ओस् आम् ङीयोस् सुप् इति। एवञ्च तिङ् इत्यत्र तिप्तस्जि सिप्तस्थमिब्बस्मस्तातान् जथा साथां द्वमिड्वहि महिङ् इति एषः प्रत्ययसमूहः वर्तते। एषु प्रत्ययेषु कश्चन प्रत्ययः यदा अन्ते भवति तदा यः शब्दसमूहः भवति सः पदसंज्ञां लभते इति अस्य सूत्रस्य आशयः। एवञ्च तदनन्तरम् एषा पदसंज्ञा नैकत्र पाणिनिना प्रयुक्ता वर्तते। पुनश्च ह्रस्वं लघु इति किञ्चित् सूत्रमस्ति। अत्र लघुसंज्ञा विहिता। कस्य लघुसंज्ञा इति चेत् ह्रस्वस्य स्वरस्य लघुसंज्ञा भवति। ह्रस्वसंज्ञा च कस्य इति आदौ एव ऊकालो ह्रस्वदीर्घप्लुतः इति इत्यत्र उक्तमासीत्। पुनश्च उच्यते संयोगे गुरुः। इदानीम् अत्रापि ह्रस्वशब्दस्य अनुवृत्तिर्जायते। एवञ्च यदा संयुक्तवर्णः परे भवति तदानीं ह्रस्वस्य गुरुसंज्ञा भवति इति एतस्य सूत्रस्य अर्थः। पुनश्च दीर्घञ्च इति सूत्रमस्ति। एतदपि सूत्रं गुरुसंज्ञां करोति। दीर्घः स्वरः अपि गुरुसंज्ञकः भवति। एतादृश लघुगुरुसंज्ञे कृते पाणिनिना पुनश्च एतयोः प्रयोगः अपि नैकत्र कृतः। यथा पुगन्तलघूपधस्य च इत्यत्र लघुसंज्ञायाः प्रयोगः कृतः। पुनश्च सन्वल्लघूनि चङ्परे नग् लोपे इत्यत्र लघुसंज्ञायाः प्रयोगः कृतः। एवञ्च इजादेश्च गुरुमतो नृच्छः इत्यत्र गुरुसंज्ञायाः प्रयोगः वर्तते। एवञ्च एतादृशसंज्ञाः पाणिनिना अनेन प्रकारेण प्रयुक्ताः वर्तन्ते। एवम् आहत्य सिद्धान्तकौमुद्याः संज्ञाप्रकरणस्य विमर्शः अमुभिः संज्ञाभिः समाप्तिं याति। अस्मिन् पाठे प्रामुख्येन निपातसंज्ञाः कस्य कस्य भवन्ति इति चिन्तितं। तत्रैव निपातसंज्ञायामपि अवान्तरसंज्ञाः काश्चन सन्ति। यथा
उपसर्गसंज्ञा पुनश्च गतिसंज्ञा तयोः संज्ञयोः अपि चिन्तनं कृतं। ततः परम् अस्माभिः नवेति विभाषा स्वं रूपं शब्दस्य शब्दसंज्ञा एवञ्च येन विधिस्तदन्तस्य इति एतद् अत्यन्तम् आवश्यकं संज्ञात्रयम् अधीतं। तदनन्तरं पुनः काश्चन अवान्तरसंज्ञाः पद गुरु लघु इत्यादि संज्ञाः अस्माभिः अधीताः। एतेनैव एषः पाठः समाप्तिं गच्छति। धन्यवादः।